अथाष्टमः सर्गः। स तस्य मध्ये भवनस्य संस्थितो महद्विमानम् मणिरत्र चित्रितम् प्रतप्तजाम्बूनदजालकृत्रिमम् ददर्श धीमान् पवनात्मजः कपिः। तदप्रमेयप्रतिकारकृत्रिमम् कृतम् स्वयं साध्विति विश्वकर्मणा। दिवङ्गते वायुपथे प्रतिष्ठितम् व्यराजतादित्यपथस्य लक्ष्मतत्। न तत्र किञ्चिन्न कृतम् प्रयत्नतो न तत्र किञ्चिन्न महार्हरत्नवत्। न ते विशेषा नियताः सुरेष्वपि न तत्र किञ्चिन्न महाविशेषवत्। तपः समाधान पराक्रमार्जितम् मनः समाधान विचारचारिणम् अनेक संस्थान विशेष निर्मितम् ततस्ततस्तुल्य विशेष निर्मितम्। मनः समाधाय तु शीघ्रगामिनम् दुरासदम् मारुततुल्यगामिनम्। महात्मनाम् पुण्यकृताम् महर्धिनाम् यशस्विनामग्र्यमुदामिवालयम्। विशेषमालम्ब्य विशेष संस्थितम् विचित्रकूटम् बहुकूटमण्डितम्। मनोभिरामम् शरदिन्दु निर्मलम् विचित्रकूटम् शिखरम् गिरेर्यथा। वहन्ति यत्कुण्डलशोभितानना महाशना व्योमचरा निशाचराः। विवृत्तविध्वस्त विशाललोचना महाजवा भूतगणाः सहस्रशः। वसन्तपुष्पोत्करचारुदर्शनम् वसन्तमासादपि चारुदर्शनम्। सपुष्पकम् तत्र विमानमुत्तमम् ददर्श तद्वानरवीरसत्तमः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 8मः सर्गः।